శ్రీరామాయణ సుందరకాండే ద్విపంచ సర్గ ప్రారంభ அப்படின்னு சொல்லிட்டு 58 சர்க்கத்துக்குள்ள போகும். நிறைய தர்மங்கள் ஸ்லோகத்தை கேட்கும்போது உங்களுக்கு புரிகிற மாதிரி சொல்லிடுங்க. तस्य तद्वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयन्तस्य वनं रावणक्रोधमूर्च्छितः भवेतस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवनो दैत्यं नाहमेने विभीषणः तं रक्षोधिपतिं क्रुद्धं तच्च कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यविधौ स्थितः यच्चितार्थस्ताम्ना पूज्यं सप्रतिजग्रजम् उपादिनमर्थं वाक्यं वाक्यविशारदः क्षमस्वरोषं त्यजराक्षसेन्द्र प्रसीदमद्वाक्यमदं शृणुष्व पदं न कुर्वन्ति परावरज्ञादूतस्य संतो वसुधानिपेत्राः राजधर्मविरुद्धं च लोकमर्त्यश्च गरितं तव चास्त्रसंवीर कपेरस्य प्रमापनं धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः परावरज्ञो भूतानां तमेव परमार्थवित् गृह्यन्ते गिरिरोषेण क्वादृशोऽपि विपश्चितः ततः शास्त्रविमस्कृतं श्रमयेव हि केवलम् तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासदयुक्तायुक्तं विचित्य दूते दण्डो विधीयता विभीषणवचस्कृत्वा रावणो राक्षसेश्वरः रोषेण महता विष्टो वाक्यम् उत्तरमब्रवीत् न पापानां पथे पापं विद्यते शत्रुसूदन तस्मादेनं वदिष्यामि वानरं पापकारिणम् धर्ममूलं बहुरोषयुक्तम् अनार्ययुक्तं वचनं निशम्य उवाच वाक्यं परमार्थं विभीषणो बुद्धिमतां परिष्टः प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थयुक्तं वचनं शृणुष्व दूतानवभ्यान् समरेण राजन् सर्वेण सर्वत्र वदन्ति सन्तः असंशयं संशयं प्रवर्धः कृतं ह्यनेन अप्रियमप्रमेयं न दूतवभ्यां प्रवदन्ति सन्तः दूतस्य दृष्टा बहवो हि दण्डाः वैरोग्यमङ्गेशकशाभिघातो मौढ्यं तथा लक्षणसन्निपातः एतानि दूते प्रवदन्ति दण्डान् वदस्तु दूतस्य गणस्य कोऽपि कथञ्च धर्मार्थविलीनबुद्धिः परापरप्रत्यनिश्चितात्सः भवद्विजक्कौमवसे दृष्टेत् कोपं न यच्छन्ति सत्त्ववन्तः धर्मवादेन च लोकवृत्तेन शास्त्रबद्धग्रहणेषु चापि विद्यते कश्चित्तमवीरतुल्यस्तम्भित्तमः सर्वसुरासुराणां शूरेण वीर्येण निशाचरेन्द्र सुरासुराणामपि दुर्जयेन त्वया प्रगल्भासुरदैत्यसङ्घाजिताश्च युद्धेष्वसकृन्नरेन्द्राः इत्थं विडस्यामलदैत्यशत्रोः शूरस्य वीरस्य तवाजितस्य